प्राणाद्वायुरजा
विश्वकर्मणः समवर्तकाधि तत्सत्त्वष्टा विदधद्भूतमेति तत्पुरुषस्य विश्वमादानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिस्तरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् अदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ईष्टते लक्ष्मीस्तपत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा तच्चैयोराग्निमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्मद्विपदे शं चतुष्पदे ॐ शान्तिः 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 ॐ गोपां पुष्पं वेद पुष्पवान् प्रजावान् अस्मान् भवति चन्द्रमा वा अपां पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यकपद आयतनं वेद आयतनवान् भवति आपो वा अमुष्यकपद आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै
पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ शान्ति शान्ति शान्तिः शरपथभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व साईश्वर अपराधसहस्राणि क्रियन्ते वर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व साईश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर हरिः ॐ तत्सत् श्री साईश्वरार्पणमस्तु स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीमहीषाः ॐ ब्राह्मणेभ्यः शुभमस्तु नित्यं समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्ति शान्ति शान्तिः Do you have any advice or recommendations that you want to share for the future generations? Swami is not in physical presence, but Swami, if you think Swami is going to be, Swami is in physical presence, you can crystallize it. Mm-hmm. Right? So you need to get integrated with Swami, right? Mm-hmm. If you go to Puttaparthi, the samadhi is very potent. It still vibrates, Mm-hmm. right? It still vibrates. And I still remember after Swami, his Mahasamadhi, before they built the samadhi, it was a pit with Swami singing filled with vibhuti. Mm-hmm. And I used to sit on the side, and I could still feel Swami's energy coming through, right? And then they built the top part of it, right? Okay. You touch it, it does change it. Any holy person, that's why there's a samadhi. Holy people have samadhi because it's got vibrational. No. Not only the Satguru now, you've got all the vibration of all the people coming there. So if you want a query, you go there and ask Swami. But even if you don't get the opportunity to do that, you can crystallize Swami. He is holding your hand. That's why the difference between a guru and a Satguru. Yeah, there's no time and space. He's always there. You're asleep or awake, as long as you connect, you'll be in the same frequency, which is the hard part. So Swami is here Mm-hmm. to make sure that you are not born again. That's his job. Right. The trials and tribulations are a part of being with Swami. The closer you get, the more the trauma you have. But your reaction to the trauma, right? If your reaction to trauma, as our speaker said, needs to be muted. That's a practice of spirituality. Okay. So you don't react that much, You're still smiling outside. Yeah. Right?
So that's very critical, and that's as Swami says, that's where the spiritual training is. Okay. Right. That's what you call out, Swami will come. Mm. लंबोदर हे गौरी नंदना लंबोदर हे गौरी नंदना विनाशक शुभानना विघ्न विनाशक शुभानना सिद्धि विनायक हेतुक भंजना सिद्धि विनायक हेतुक भंजना असुर विनाशक शुभानना असुर विनाशक शुभानना गौरी नंदना मूषिक वाहना गौरी नंदना मूषिक वाहना विघ्न विनाशक शुभानना विघ्न विनाशक शुभानना लंबोदर हे गौरी नंदना विघ्न विनाशक शुभानना सिद्धि विनायक हेतुक भंजना असुर विनाशक शुभानना गौरी नंदना मूषिक वाहना विघ्न विनाशक शुभानना विघ्न विनाशक शुभानना
मानस भजरे गुरुचरणम् मानस भजरे गुरुचरणम् साई चरणं प्रणमाम्यहम् सत्य साई चरणं प्रणमाम्यहम् सत्य साई चरणं प्रणमाम्यहम् सत्य साई चरणं प्रणमाम्यहम् हृदय विराजित चरणम् निर्मल हृदय विराजित चरणम् सकल चराचर व्यापक चरणम् सकल चराचर व्यापक चरणम् भवसागर उद्धारक चरणम् भवसागर उद्धारक चरणम् साई चरणं प्रणमाम्यहम् सत्य साई चरणं प्रणमाम्यहम् सत्य साई चरणं प्रणमाम्यहम् मानस भजरे गुरुचरणम् साई चरणं प्रणमाम्यहम् सत्य साई चरणं प्रणमाम्यहम् हृदय विराजित चरणम् सकल चराचर व्यापक चरणम् भवसागर उद्धारक चरणम् भवसागर उद्धारक चरणम् साई चरणं प्रणमाम्यहम् सत्य साई चरणं प्रणमाम्यहम् सत्य साई चरणं प्रणमाम्यहम् मानस भजरे गुरुचरणम् अम्ब शङ्करी परमेश्वरी शशिशेखरी अम्बा अम्ब शङ्करी परमेश्वरी शशिशेखरी अम्बा
जगदीश्वरी माहेश्वरी अम्बा सर्वेश्वरी जगदीश्वरी माहेश्वरी अम्बा अम्ब सुन्दरी गुणमञ्जरी शिवशङ्करी अम्बा अम्ब सुन्दरी गुणमञ्जरी शिवशङ्करी अम्बा कादम्बरी श्वेताम्बरी हरिसोदरी अम्बा कादम्बरी श्वेताम्बरी हरिसोदरी अम्बा अम्ब शङ्करी परमेश्वरी शशिशेखरी अम्बा सर्वेश्वरी जगदीश्वरी माहेश्वरी अम्बा अम्ब सुन्दरी गुणमञ्जरी शिवशङ्करी अम्बा कादम्बरी श्वेताम्बरी हरिसोदरी अम्बा कादम्बरी हस्ताम्बरी हरिसोदरी अम्बा कादम्बरी श्वेताम्बरी हरिसोदरी अम्बा अम्ब शङ्करी परमेश्वरी शशिशेखरी अम्बा गिरिधारी लाल श्याम गोपाल गिरिधारी लाल श्याम गोपाल
बाल नंद गोपाल यशोदा के बाल नंद गोपाल ईश्वराम्ब प्रिय साई गोपाल ईश्वराम्ब प्रिय साई गोपाल गिरिधारिला श्याम गोपाल नटवरला मदन गोपाल मधुरानाथा कृष्ण गोपाल श्री मधुसूदन मुरली गोपाल यशोदा के बाल नंद गोपाल ईश्वराम्ब प्रिय साई गोपाल ईश्वराम्ब प्रिय साई गोपाल गिरिधारिला हे अनाथ नाथ साई तुम हो अंतर्यामी हे अनाथ नाथ साई तुम हो अंतर्यामी तुम हो मेरे भगवान तुम हो मेरे भगवान दीन दुख भंजन सहारा दो मुझे दीन दुख भंजन सहारा दो मुझे ओ मेरे साईं भगवान ओ मेरे साईं भगवान हृदय मंदिर में आओ साईं मेरे हृदय मंदिर में आओ साईं मेरे दीजो कृपा वरदान दीजो कृपा वरदान तुम हो मेरे भगवान तुम हो मेरे भगवान हे अनाथ नाथ साई तुम हो अंतर्यामी तुम हो मेरे भगवान
ओ मेरे साईं भगवान हृदय मंदिर में आओ साईं मेरे दीजो कृपा वरदान तुम हो मेरे भगवान तुम हो मेरे भगवान हे अनाथ नाथ साई तुम हो अंतर्यामी भजन बिना सुख शांति नहीं हरि नाम बिना आनंद नहीं हरि नाम बिना आनंद नहीं हरि भजन बिना शांति नहीं जप ध्यान बिना संयोग नहीं जप ध्यान बिना संयोग नहीं प्रभु दर्श बिना प्रज्ञान नहीं दय धर्म बिना सत्कर्म नहीं भगवान बिना कोई अपना नहीं हरि नाम बिना परमात्मा नहीं हरि नाम बिना परमात्मा नहीं हरि भजन हरि नाम बिना आनंद नहीं हरि नाम बिना आनंद नहीं हरि भजन बिना सुख शांति नहीं కర్మదాట వశమా నరుడా కర్మదాట వశమా కర్మదాట వశమా Is it possible for you to run away from the destiny? ఘనపాఠంబులు చదివిన గాని కులదేవతలను కొలచిన గాని కారడవులకే పోయిన గాని కఠిన తపస్సులే చేసిన గాని కర్మదాట వశమా నరుడా కర్మదాట వశమా కర్మదాట వశమా You may go through sacred texts, you may worship the family deity, you may go to the forest, undertake deep penance, but you cannot run away from the consequences of your action, the fate and the destiny. చిన్న చెల్లిమిలో ముంచిన గాని ఎన్ని సముద్రములు నించిన గాని కడవెంతోరా నీరంతేరా కావాలన్నను ఎక్కువ రాదుర కర్మదాట వశమా నరుడా కర్మదాట వశమా కర్మదాట వశమా You may dip it in a small pond or in a mighty ocean. As is the container, so will be the collection of the water. You cannot collect even సముద్రంలో more. ఎక్కువ నీరు ఉండాదని ఆ కడవను తీసుకుపోతే ఎక్కువ నీరు దాంతో పట్టదు
ఎంత కడవో అంత నీరే పడుతుంది. Because it's the mighty ocean, you cannot expect more of water. చిన్న చెలిమిలో ముంచితే ఆ కడవెంతో అంతే నీరు పడుతుంది. It may be a small pond, you can collect as per the కనుక నీ container. హృదయం ఎంతో నీ యొక్క ఫలము అంతే. As is the heart, so is the experience. కనుక ఇప్పుడు నీవు ఫలాన్ని పెంచుకోవాలంటే హృదయాన్ని పెంచుకోవాలి. If you want experience, expand your heart. హృదయం విశాలము గావించుకోవాలి. You should have broad heart. जय जगदीश हरे स्वामी सत्य साई हरे भक्त जना संरक्षक भक्त जना संरक्षक पति महेश्वरा ओम जय जगदीश हरे शशिवदना श्रीकरा सर्वा प्राणपते स्वामी सर्वा प्राणपते आश्रित कल्पलतिका आश्रित कल्पलतिका आपद्बान्धवा ओम जय जगदीश हरे मातपिता गुरुदैवमु मरियन्तयु नीवे स्वामी मरियन्तयु नीवे नाद ब्रह्म जगन्नाथा नाद ब्रह्म जगन्नाथा नागेन्द्र शयना ओम जय जगदीश हरे ओंकार रूप ओजस्वी साई महादेवा सत्य साई महादेवा मंगल आरती अंदुको मंगल आरती अंदुको मंदर गिरिधारी ओम जय जगदीश हरे नारायण नारायण ओम सत्य नारायण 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 ओम नारायण नारायण ओम सत्य नारायण नारायण ओम सत्य नारायण नारायण ओम जय सद्गुरुदेवा नारायण नारायण ओम सत्य नारायण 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 ओम नारायण नारायण ओम सत्य नारायण नारायण ओम सत्य नारायण नारायण ओम जय सद्गुरुदेवा नारायण नारायण ओम सत्य नारायण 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 ओम नारायण नारायण ओम सत्य नारायण नारायण ओम सत्य नारायण नारायण ओम जय सद्गुरुदेवा ओम शांति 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 समस्त लोकाः सुखिनो भवन्तु समस्त लोकाः सुखिनो भवन्तु समस्त लोकाः सुखिनो भवन्तु ओम शांति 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 जय बोलो भगवान श्री सत्य साई बाबा जी की जय।